ओम श्री गुरुभ्यो नमः। हरि ओम। अथ अथर्ववेदस्य अन्नं सूक्तम्। ओम यदन्नद्मे बहुधा विरूपं हिरण्यमस्वामुतगामजामभिं यदेव किञ्चा प्रतिजाग्रहाहमग्निद्वे मग्निष्टद्धोता सुहूतं कृणोतु यन्माहुतमहूतमा जगाम दत्तं पितृभिरनुमतं तं मनुष्यैः यस्मान्मे मन उदीवरराराजीत्यग्निष्टद्धोता सुहूतं कृणोतु यदन्नमद्मनृतेन देवादास्यन्नदास्यन्नुतसं गृह्णामि वैश्वानरस्य महतो महिम्ना शिवामश्रियं मधो मदस्त्वन्नम्। अथ अथर्ववेदस्य वाजिकरणं सूक्तम्। ॐ यथासितः प्रथय देवशाव अनुभवंसि कृण्वन्न सूरस्य मायया एवाते सहसायमर्कोऽङ्गेनाङ्गं संसामकं कृणोतु यथा पशस्तायाधरं वातेन स्थूलभं कृतम् यावत्परस्वतः पशस्तावत्ते वर्धतां पशः यावदङ्गीनं पारस्वन्तं हस्तीनं गर्दाभं च यत् यावदश्वस्य वाजिनस्तावत्ते वर्धतां पशः। ओम अथ अथर्ववेदस्य सामनस्यं सूक्तम्। ओम एहयातु वरुणः सोमो अग्निर्बृहस्पतिर्वसुभिरेहयातु अस्य श्रियामुपसंयात सर्व उग्रस्य चेत्तुः सम्मानस प्रजसजाताः यो वसुष्मो हृदये स्वन्तराकूतिर्यावो मनसि प्रविष्टा तां सीवयामि हविषा घृतेन मयि सजात रमतिर्वो अस्तु इहेवस्तमापयाताध्यस्मन् पूषा परस्तादपादन्ते वः कृणोतु इहेवस्तमापयाताध्यस्मान् पूषा परस्तादपादं वः कृणोतु वास्तोस्पनिरनुभोजो हवितुमयि सजात रमतिर्वो अस्तु। ओम अथ अथर्ववेदस्य सामनस्यं सूक्तम्। ओम संवः प्रजत्तां स्तन्वा अस्सम्मनांसि समुव्रता। ओम अथ अथर्ववेदस्य सामनस्यं सूक्तम्। ओम संवः पृच्यन्तां तन्वा अस्सम्मनांसि समुव्रता। शम्भोऽयं ब्रह्मणस्पतिर्भगः शम्भो अजीगमत् संज्ञपानं वो मनसोऽथो संज्ञपानं हृदः अथो भगस्य यच्छान्तं तेन संगोपयामि वः यथादित्या वसुभिः सम्बभूवुर्मरुद्भिरुग्रा अहरुणीयमानाः एवात्रीणामन्नरुहुणीयमानान् इमान् जता
जनान् सम्मानसस्तुधीः अथ अथर्ववेदस्य सपत्नक्षयणं सूक्तम् ॐ निरमुं नूद ओकाशः सपत्नो यः प्रूतन्याति नैर्वाध्येन हविषेन्द्रायणं पराशरीति परमान्तं परावतमिन्द्रो नुदतु वृत्रः यतो न पुनरायति सस्वतीभ्यः समाभ्यः एतु तिस्रः परावत एतु पञ्चजनाम् अति एतु तिस्रो तिरोचनायतनो पुनरायति सस्वतीभ्यः समाभ्यो यावत् सूर्यो असद्दिवि हरिः ओम्।